श्रीगुरुभ्यो नमः दशकम् इरु जम्बूद्वीपवर्णनम् मध्योद्भवे भुव इलावृतनाम् निवर्षेः गौरीप्रदानवनिता जनमात्रभाजी मन्त्रनुदिभिः समुपास्यमानम् सङ्कर्षणात्मकम् अधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्षिभिर् परिणोयमाणम् कल्पान्तगूढ निगमोद्धरण प्रवीणम् द्यायामि देव हयशीर्षतनुं भवन्तम् द्यायामि दक्षिण गते हरिवर्ष वर्षे प्रह्लाद मुख्य पुरुषैः तुङ्गशान्तधवळ कृतिमेकशुद्ध ज्ञानप्रदं नरहरिं हरिं भगवन् भवन्तं वर्षे प्रतीचि ललितात्मनिकेतुमाले लीलाविशेष ललिता लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानम् तस्याः प्रियाय धृतकामतनुं भजे त्वा रम्येऽप्युदीचि कलु रम्यकनाम्नि वर्षे तद्वर्षनाथ मनोवर्य सपर्यमानं। भक्तैकवत्सलम् अमत्सरहृत्सुभांतं। मत्स्याकृतिं भुवननाथ भजे भवन्त वर्षं हिरण्मय समाह्वयम् आसीनमद्रि धृतिकर्मटकामटाङ्गम् संसेवते पितृगणः प्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रिययादरण्या संसेवितो महितमन्त्रनुति प्रभेदैः दंशाग्रगृष्टगणपृष्ट गरिष्ठ वर्ष्मा त्वम् पाहि विज्ञनुत यज्ञ वराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मनः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारदखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु रक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनि वह्निरूपम् क्रौञ्चेऽम्बुरूपमत वायुमयं च शाके त्वां ब्रह्म रूपमयि पुष्कर नाम्नि लोकाः

पातालमूलभुविशेषतनुं भवन्तो लोलैककुण्डलविराजिसहस्रशीर्षो नीलाम्बरं धृतहलो भुजगाङ्गनाभिः जुष्टं भजे हर गदान् गुरुगेहनाथ श्री हरये नमः श्रीहरये नमः श्रीहरये नमः